Hi friends, welcome to my channel. ଆଜି ଆମ ଇନଷ୍ଟିଚ୍ୟୁଟ୍ରେ କେମିତି ପୂଜା ସବୁ ପାଳନ କଲେ ପିଲାମାନେ, ଦେଖିବା। ମତ୍ସ୍ୟହୃତବାଦనం କାଞ୍ଚନ ଶୁକ୍ଳଧାନ୍ୟं ମୁକ୍ତା ମାଣିକ୍ୟରାଜ କୁରୁବନ୍ତୁ। ଏଠି ସାର୍ 2 ଜଣ ବସିଛନ୍ତି, ପୂଜା ଚାଲିଛି। ଓଁ ମଙ୍ଗଳଂ ଭଗବାନ ବିଷ୍ଣୁ ସତଦୁଃଖ ସନ୍ଦନ୍ତି ସତଦୁଃଖ ବିନାଶିନୀ ସୁଖଦା ଭବଦା ଗଙ୍ଗା ଗଙ୍ଗେଙ୍ଗ ପରମାଙ୍ଗତି ଗଙ୍ଗାତ୍ମନି ନମନ୍ତରାତ ପ୍ରାଣାତ୍ମ। ସାର୍ ପୂଜା ସାରି ଆସି ପିଲାମାନଙ୍କ ସହିତ ଆଲୋଚନା, କଥାବାର୍ତ୍ତା କରୁଛନ୍ତି। ଭାଇ। ସାର୍ ଏଠି କିସ ଭୋଗ ପ୍ରସ୍ତୁତିରେ ଲାଗିଛନ୍ତି। ପଳି ପଳି। ରୋହିତ। ଚାଲ, ଏବେ ଦେଖିବା ବାହାରେ କ'ଣ କ'ଣ ହେଉଛି ସବୁ। ଏଠି ସାର୍ଙ୍କ ମାମା ଯାଉଛନ୍ତି କଥା ହେବା ପାଇଁ ପିଲାମାନଙ୍କ ସହିତ। ଏନ୍ଜୟ ଆଜି ପୁରା ସମସ୍ତେ। ଏଠି ବସିଛନ୍ତି ଜଣେ ମ୍ୟାଡ଼ାମଙ୍କ ବାବା। ଗଣପତି ନମଃ ପାଦାସनं ସମର୍ପୟାମि। विघ्नवदन्त निवारणे सिन्धु वरदानुभानो समस्तवसदिवं भजामि। राजराधिमाणिकमौलिगते नमो गणपते। आसनं गन्धं पुष्पं गोपतिनाथमल्याति सर्वप्राणादिगन्धं गणपते गणपते होरानं तत्तु सन्दो वरुणाति समर्पयामि। विघ्नेश्वराय वरदाय सुरप्रियाय लम्बोदराय सकलाय जगद्धिताय नागाननाय विविधगौरीसुताय गौरीसुताय गणनाथ नमो नमस्ते। श्रीरङ्गै त्वमेव च गणायक गणपते नमासनं नमः पादासनं पाद्यं नमः विगोदकङ्का गन्धं नमः पुष्पाणि मन्थनं गोदिवाद्यमल्लादि समर्पयामि। नमोदेवी गणपति गन्धं नरं दुराधरसं नित्यपुष्पं करीश्वरी ईश्वरीं सर्वभूतानां गन्धमयं गन्धं समाजगतं वरसूत्रस्य निर्मितं मया निवेदितं मुक्त्याज्ञानानिगं परमेश्वरी दिव्यरत्नं समाजगतं वन्दे भानुसमप्रभं प्राणसवयो सन्ति मङ्गलं करणं सुरेश्वरी बहुपुष्पं समन्विते ग्रन्थिकमाल्यस्य निर्मितं मया निवेदितं ଝୁଣା ସରାଟା ନେଇ ଆସ। ଝୁଣା ସରାଟା। वायुगन्धं सुपरिपाद्यमर्यादे पुनर्नाद्यगन्धं पुष्पाणि विभूषणं ऐकते मुक्तिकानां आरात्मकां समस्तपदिगं ନା, ସେଇଠି ଅଛି ଝୁଣା ସବୁ, ସେତିକିରେ ଦେଖି। परिपरिते आनन्देन विज्ञानादिगता मनुति चक्रपाणि विश्वराज गणपति वायु चक्षुरुदेवैतमानङ्गाङ्ग्रिङ्ग्रङ्ग्रङ्ग्रङ्ग सङ्ग प्राणय प्राणय स्थितं भीमा सरदा सुता वायु वायु नमो देवी गणपते नमो गणपते सदा नमो तत्तु नमो देवी गणपताय भगवते नमः शिवेन गन्धं पुष्पं नमः समर्पयामि। सर्वमस्तूलतनो गजेन्द्रवदनं लम्बोदराति सर्वगन्धं पुष्पं समर्पयामि। सत्ररङ्गपरि समुद्र परि समुद्र परि समुद्र गोमय गतेन परि उदित्य उदित्य नवासजलन मुख्य मुख्य अग्निदानं रक्षुभिरमवायु जलन मुख्य मुख्य अग्नि सदैनमग्निमञ्जाचनमग्नि। सर्वदेवेभ्यो नमो देवाय नन्दो सर्वदेवेभ्यो नमो देवाय गायो नमो स्वाहा। गौरवदेवीं नमानमदस्ति पुनन्तो पुनस्तां समिदतां अनुवदेवता सन्तो गौरवदेवाय। हाँ तो कोई नहीं चिमटी गौरवदेवाय शुभं भवन्दानं तत्तु सर्वदेवेभ्यो नमो देवाय नमो देवीं वरदाग्निनं आसनं स्वाहा। भगवत्याग्निनं त्र्यम्बकं ददामहि सुगन्धि वृष्टिवरधनं सर्वारोगमिवन्दनादं शिवाय मारुताय स्वाहाय नमः शिवाय। ॐ अम्बिके मारुते गणमानयति गच्छनं सुभद्रं सुभद्रतां स्वाहाय दुर्गाय। अम्बिके मारुते गणमानयति गच्छनं सुभद्रं सुभद्रतां दुर्लभासं स्वाहाय दुर्गतये। ॐ स्वाहाय गणपतये। ॐ स्वाहाय गणपतये। हृदयरमदताय नमो त्र्यम्बकं यजामहे सुगन्धि पुष्टिवरधनं लक्ष्मीनारायणाय नमः स्वाहा। नारायणाय स्वाहा। लक्ष्मीनाथाय स्वाहा। लक्ष्मीवल्लभाय स्वाहा। जगन्नाथ बलभद्रदेवाय स्वाहा। सुभद्रामदेव्यै स्वाहा। दारुब्रह्म जगन्नाथाय स्वाहा। दारुब्रह्म जगन्नाथाय स्वाहा। ପାରୁନାହିଁ ନାହିଁ ତା ଭିତରେ କହିଥିଲେ ମୁଁ ନେଇ ଆସିଥାନ୍ତି ଘରୁ ନେଇ ଆସିଥାନ୍ତି ଆମର ଢେରଗୁଡ଼ା। मारुद्राय नमः स्वाहा। रामेश्वर महादेवाय नमः। रामेश्वर महादेवाय नमः स्वाहा। चंद्रशेखर महादेवाय स्वाहा। पार्वतीश्वर महादेवाय नमः स्वाहा। पार्वतीश्वर महादेवाय नमः स्वाहा। रामेश्वर महादेवाय नमः स्वाहा। चंद्रशेखर महादेवाय नमः स्वाहा। ହଉ ଆଚ୍ଛା, ପୁଷ୍ପାଞ୍ଜଳି ଦେବ। ନଡ଼ିଆ କିଏ ଫଟେଇବାର ଅଛି? ନଡ଼ିଆ ଏଇ ରତି ରତି ଆଗେ ରତି ତିନି ଚାରି। ଏବେ ହୋମ ସବୁ ଆଳତି ପାଇଁ ନନା ସଜ କଲେଣି। ହୋମ ପରେ ଆଳତି କରିବେ ନନା। चन्दनं वन्दते नित्यं पवित्रपापनाशनं नित्यं लक्ष्मीः वसन्ति सर्वदा। ଏସବୁ ପିଲାମାନେ ବସିଛନ୍ତି। ଲକ୍ଷ୍ମୀ। वसन्ति सर्वदा पवित्रपापनाशनं आपदा हरति नित्यमलक्ष्मी ବସନ୍ତି ସର୍ବଦା। ଦେବୀ ବିଷ୍ଣୁ ନମଦାଦି। ଏନେ ହାତ ଦିଅ। ନାରାୟଣ ଦତ୍ତ ଦେବାୟ। ବାଁ ହାତ ଆଗେ ଦିଅ, ତାପରେ ଡାହାଣ ହାତ ଦିଅ। ନମ ବିଷ୍ଣୁ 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 ନମଦା ନମ ଦତ୍તુରାୟ। ହାତ ପକେଇବ। ଗଜେନ୍ଦ୍ରବଦनं ଲମ୍ବୋଦରଂ ସୁନ୍ଦରଂ ସନୁମଧୁଗନ୍ଧଲବ୍ଧବ୍ୟାଲୋଡ଼ଗଣ୍ଡସ୍ଥଳं ଗନ୍ଧାଘାତବିଦାରିତା ଗିରିବରେ ସିନ୍ଧୁରଶୋଭାକରଂ ମୁଁ ତ ବହୁତ ସେୟା କହୁଛି, ମୁଁ ତ ବନ୍ଦେ ଶୈଳସୁତାସୁତ ଗଣପତିं ସିଦ୍ଧିପ୍ରଦो କାମଦं। ବିଘ୍ନରାଜ ଗଣପତି ତବ ଶ୍ରୀଚରଣାରବିନ୍ଦେ ଏଷ ପୁଷ୍ପାଞ୍ଜଳି ସମର୍ପୟାମି। ହଁ, ସରିଗଲା। ଆଉ କିଏ କାଟିବେ? ହଁ, ଆମେ। ଗୌରାଙ୍ଗୀତିହସ୍तं ପ୍ରସନ୍नं ପଦମାସୀनं ସମସ୍ତାଙ୍ଗସ୍ଥିତମଘରଗणे ଜାଗ୍ରକୃତିବସାनं ବିଶ୍ୱାଦ୍ୟं ବିଶ୍ୱବନ୍ଦं ନିଖିଳଭୟହରं ପଞ୍ଚବକ୍ତ୍ରं ତ୍ରିନେତ୍ରं ଶିବାୟ ତବ ଶ୍ରୀଚରଣାରବିନ୍ଦେ ଏଷ ପୁଷ୍ପାଞ୍ଜଳି ସମର୍ପୟାମି। ନନ୍ନା, ପୂଜା ସରିଗଲା। विघ्नेश्वराय वरदाय सुरप्रियाय लम्बोदराय सकलाय जगद्धिताय साधारणाय विभुजज्ञ विभुसुताय गौरीसुताय गणनाथ नमो नमस्ते। यशोदे पुत्रवपुत्रं जगहिं गणनायक विघ्नरायो नम सन्तं पदमासनस्थं सदनरमगुणं पञ्चवक्त्रं त्रिनेत्रं स्थूलं वज्रं दगडगं वरसुमवैदं दक्षिणाङ्गे वहन्तं नागं वासं सगणनं साङ्गपुंसं वामभागे नानालङ्कार स्फटिकमणिनिभं वागुतिः संनमामि। नमो शिवाय नमो गणपते नमो वासुदेवाय नमो नमः ଶ୍ରୀଚରଣାରବିନ୍ଦେ ଏଷ ପୁଷ୍ପାଞ୍ଜଳି ସମର୍ପୟାମି। ଆଉ କିଏ ଅଛି ସବୁଠୁ ଆଉ କିଏ ଅଛି କିରେ? ପୁଷ୍ପାଞ୍ଜଳି। ଦେଖିବ ଯେମିତି କିଏ କେତେ ଥର ନଡ଼ିଆ ଫଟଉଛି। ଯା, ଆଉ କିଏ ରହିଲା? ଚାଲ। ଜୁହାର କର, ଜୁହାର କର ସବୁ। দেখলাম না, ଆଉ କିଏ ଅଛି? ଆଉ କିଏ ରହିଲା କି ଛୁଆମାନେ? ଏଇଟା। ଆଉ କିଏ ଫଟେଇବାର ଅଛି? ହଁ। ତେଲ ନଡ଼ିଆ ତେଲ। ମୁଁ ଫୁଟେଇନି ମୁଁ। ଠିଆ ଠିଆ ଠିଆ, ଦେଖ ଭଲ ଭିଡ଼ିଓ କରୁଛି। ଦିଦିଙ୍କ ମୁହଁ ଦେଖାଉନି। ଦେଖା ଦିଦି, ଦେଖା, ଦେଖାଲା। ନା। ଭୋଗ ତାର ଭୋଗ କେତେ ଲାଗେ? ଏଇଆଡ଼େ ଏଥର ଲାଷ୍ଟରେ ପିଲାମାନେ ଭୋଗ ଖାଉଛନ୍ତି ଘରକୁ ଯିବେ ବୋଲି। ଯାଇ ଯିବାକୁ ଭୋଗ ଖାଉଛନ୍ତି। ଏପଟେ ଏପଟେ। ଦେଇନାହିଁ। ଚାଲନ୍ତୁ, ଏବେ ଲାଷ୍ଟରେ ଆଉ ଥରେ ଠାକୁରଙ୍କୁ ପ୍ରଣାମ କରିଦେବା। ବକ୍ରତୁଣ୍ଡ ମହାକାୟ ସୂର୍ଯ୍ୟକୋଟି ସମପ୍ରଭ ନିର୍ବିଘ୍ନଂ କୁରୁ ମେ ଦେବ ସର୍ବକାର୍ଯ୍ୟେଷୁ ସର୍ବଦା। Thanks for watching.